श्रीमन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अस्य श्रीविश्वावसुनामसंवत्सरस्य दक्षिणायणे हेमन्तऋतौ पौषमासे कृष्णपक्षे अद्य नवम्ये तिथौ वासराद्वासरस्तु इन्दुवासरे अद्य दिवसनक्षत्रे स्वातिनक्षत्रे महानक्षत्रे उत्तराषाढानक्षत्रे धनुस्थिते श्रीसूर्ये तुलस्थिते चन्द्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु धृतिनाम योगे गरजनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात्कार्यसिद्ध्यञ्च पञ्चकफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।